इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः वाशिंगटन डीसीं प्राप्तवान्। श्रीमान् मोदी अद्य अमेरिकीय कम्पनी समवायानाम् उच्चाधिकारिभिः सह चर्चां करिष्यति। प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् भारतेन सर्वदा मानवतां प्रति परिवार दृष्टिः रक्षिता। भारतेन निदान वस्तूनि औषधानि पीपी किट इति 95 देशेभ्यः प्रदत्तानि। भारत संयुक्त अरब अमीरातयोर्मध्ये वित्तीय सहयोगितायाः सहमति पत्राय प्रथमचक्रीया वार्ता अद्य समायोज्यते। अद्य विश्व सांकेतिक भाषा दिवसः परिपाल्यते। अपि च आईपीएल क्रिकेट प्रतियोगितायां गतरात्रौ दिल्ली कैपिटल्स दलेन सनराइजर्स दलं पराजितम्। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य देशः ऐक्यभावनया युध्यते। संकटमिदं इदानीमपि पूर्णतो न दूरीभूतम्। अतः भवन्तः अपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरणं धारयन्तु, दैहिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। औषधम् अपि समवधानता अपि। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः वाशिंगटन डीसीं प्राप्तवान्। भारतीय समुदायस्य नैके जनाः प्रधानमन्त्रिणः स्वागताय वायुस्थानके एकत्रीभूताः। चतुर्दिवसीय यात्रावधौ प्रधानमन्त्री संयुक्तराष्ट्र महासभासत्रं सम्बोधयिष्यति तथा च क्वाड नेत्री सम्मेलने प्रतिभागितां विधास्यति। अद्य श्रीमान् मोदी अमेरिकीय कम्पनी समवायानां यथा क्वालकॉम, एडोबे, फर्स्ट सोलर, ब्लैकस्टोन, जनरल एटॉमिक्स इत्येतेषां उच्चाधिकारिभिः सह चर्चां करिष्यति। प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् भारतेन सर्वदा मानवतां प्रति परिवार दृष्टिः रक्षिता। भारतस्य फार्मा उद्योगैः अल्पमूल्यात्मक निदान वस्तूनां, औषधानां, पीपीई किट इत्येतेषां च उत्पादनं विहितम्। वैश्विक कोविड 19 सम्मेलने श्रीमान् मोदी स्ववक्तव्ये उक्तवान् यत् भारतेन सूच्यौषधानि 95 देशेभ्यः प्रदत्तानि। तत्रैव सम्पूर्ण विश्वमपि भारतेन समं कोविड महामार्याः द्वितीय तरंगावधौ आसीत्। प्रधानमन्त्रिणा उक्तं यत् भारतं विश्वस्य बृहत्तमं सूच्यौषधीकरणाभियानं चालयति। तेनोक्तं सद्यः एव 2.5 कोटिमिताः जनाः एकस्मिन्नेव दिने सूच्यौषधानि स्वीकृतवन्तः। संयुक्तराष्ट्र महासभायाः 67वं सत्रं प्रचलति। ब्रिटेन, जॉर्डन, वेनेजुएला, युक्रेन देशानां नेतारः न्यूयॉर्के सत्रं सम्बोधयिष्यन्ति। विध्यनुसारं संयुक्तराष्ट्र महासचिवः एंटोनियो गुतेरसः उच्चस्तरीय चर्चायाः समुद्घाटनं व्यदधात्। राष्ट्रव्यापिनः सूच्यौषध प्रयोगाभियानस्य अन्तर्गतं देशे साम्प्रतं यावत् 83 कोटि लाभार्थिनः सूच्यौषधं प्राप्तवन्तः। स्वास्थ्यमन्त्रालयेन प्रतिपादितं यत् 61 कोटिमितानि सूच्यौषधानि प्रथम सूच्यौषधत्वेन, 21 कोटिमितानि सूच्यौषधानि द्वितीय सूच्यौषधत्वेन प्रदत्तानि सन्ति। G4 देशानां भारत, ब्राजील, जर्मनी, जापानानां विदेशमन्त्रिणः संयुक्तराष्ट्र सुरक्षा परिषदि परिष्काराणाम् आवश्यकतां ज्ञापितवन्तः, यैः एतत् प्रभावित्वं भजेदिति। भारत संयुक्त अरब अमीरातयोः मध्ये वित्तीय सहयोगितायाः सहमति पत्राय प्रथमचक्रीया वार्ता अद्य समायोज्यते। वाणिज्य मन्त्री पीयूष गोयलः तथा च यूएई विदेशमन्त्री डॉक्टर थानी बिन अहमद अल ज़ियादी ह्यः भारत यूएई सीईपीए सहमति पत्रस्य लोकार्पणं कृतवन्तौ। सामाजिक न्याय अधिकारिता मन्त्रालयः अद्य विश्व सांकेतिक दिवसं परिपालयति। नवदिल्ल्यां समायोजिष्यमाणे कार्यक्रमे सामाजिक न्यायाधिकारिता मन्त्री डॉक्टर वीरेन्द्र कुमारः मुख्यातिथिः भविष्यति। आईपीएल क्रिकेट प्रतियोगितायां गतरात्रौ दिल्ली कैपिटल्स दलेन सनराइजर्स दलं 8 क्रीडकान्तरालेन पराजितम् इति वार्ताः।